हरे कृष्णा चैप्टर 10 द ऑपलेंस ऑफ एब्सोल्यूट 10.1 श्री भगवान उवाच भूएव महाबाहो शृणु मे परमं वचः यक्तेऽहं प्रियमानाय यक्ष्यामि हितकाम्यय 10.8 अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुद्धभावा समन्वितं समन्वितः 10.9 मच्छिता मद्गता प्राणा बोधयन्ता परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषा 10.10 तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्त ते 10.11 तेषाम् एवानुकम्पार्थम् अहम् आज्ञानजं तमः नाशयामि आत्मभावस्तो ज्ञानदीपेन भास्वत 10.12 and 13 अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं आदिदेवं अजं विभुं आहुस्त्वं ऋषयः सर्वे देवर्षिर्नारदास्तथा असितो देवलो यासः स्वयं चैव ब्रवीषि मे 10.14 सर्वं एतादृतं मन्ये यन्मं वदसि केशव नाहि ते भगवन् व्यक्तिं विदुर्देवान् दानवा हरे कृष्णा